ज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्मतत्त्वं नारायणः परः नारायण परो ध्याताभ्यानं नारायणः परः सर्वं दृश्यते श्रूयते विवादबहिस्तदत्सर्वं व्याप्य नारायणस्थितः तमव्ययं कविगुं समुद्रेन्दं विश्वसम्भवात्मकोशप्रतीकाशको हृदयञ्चाप्यथोमुखो निश्याविदस्यान्तेनाभ्यामपरितिष्ठते मालमालाकुलं भाति विश्वस्यायतनं महतो तदगो शिलाभिष्कुलं भज्याकोशसन्निभं जानते सुशिलको सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः भजन्तिष्ठन्नाहारमधरः कविः अगोर्धमधशारीरश्मयसस्यन्दता स्वन्देहमापाततलमस्तकः यमध्ये वह्निशिखानीयोर्वाक्यवस्थितः नीलतो जलमध्यस्थात् विद्युल्लेखे बभास्वरा देवारशोकवत्तन्वे पीताभाः सज्जनोपमा शिखाया मध्ये परमात्मा व्यवस्थितः ब्रह्म सचिवः सह ऋष्येन्द्रस्योक्षरः परमस्वरां पुष्पं वेदावान् प्रजावान् प्रशमान् भवति प्रमादा अपां पुष्पं वेदावान् प्रजावान् प्रशमान् भवति एवं वेदापामायतनं वेदायतनवान् भवति निर्वा अपामायतनो आयतनवान् भवति अग्नेरायतनं वेदायतनवान् भवति अग्नेरायतनं आयतनवान् भवति एवं वेदापामायतनं वेदायतनवान् भवति वायुर्वा अपामायतनं आयतनवान् भवति वायोरायतनं वेदायतनवान् भवति अपो वै वायोरायतनं आयतनवान् भवति एवं वेदापामायतनं वेदायतनवान् भवति वैतपन्नपामायतनं आयतनवान् भवति मुष्यतपर आयतनं वेदायतनवान् भवति आपो वा अमुष्यतपर आयतनं आयतनवान् भवति एवं वेदापामायतनं वेदायतनवान् भवति चन्द्रमा वा अपामायतनं आयतनवान् भवति चन्द्रमस आयतनं वेदायतनवान् भवति अपो वै चन्द्रमस आयतनं आयतनवान् भवति एवं वेदापामायतनं वेदायतनवान् भवति नक्षत्राणि वा अपामायतनं आयतनवान् भवति नक्षत्राणामायतनं वेदायतनवान् भवति अपो वै नक्षत्राणामायतनं आयतनवान् भवति एवं वेदापामायतनं वेदायतनवान् भवति जन्यो वा अपामायतनं आयतनवान् भवति पर्जन्यस्यायतनं वेदायतनवान् भवति अपो वै पर्जन्यस्यायतनं आयतनवान् भवति एवं वेदापामायतनं वेदायतनवान् भवति संवत्सरो वा अपामायतनं आयतनवान् भवति संवत्सरस्यायतनं वेदायतनवान् भवति अपो वै संवत्सरस्यायतनं आयतनवान् भवति एवं वेदाक्षुनाभं प्रतिष्ठितां वेद एव तिष्ठति तद्विष्णोर्बलबाहुः दीप्तिः किं परायणो एको यद्धारयद्देवः यतीरोदसी उभे पातात् विष्णोर्बलबाहुः दीप्तिरुच्यते तदात्तारयद्देवः विष्णोरेकमुत्तमो आतनुष्व प्रतनुष्व समाधमसन्धमादित्ये चन्द्रवर्णाना समाधेयः पुमानो सिक्तगो सूर्यगतौ चन्द्रमसेन संकृते हरारञ्जनया रुद्रमुच्यते
वक्रतुण्डाय धीमहि तन्नः प्रचोदयात् पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नः प्रचोदयात् पुरुषाय विद्महे महासेनाय धीमहि षण्मुखः प्रचोदयात् पुरुषाय विद्महे सुवर्णपक्षाय धीमहि गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि विष्णुः प्रचोदयात् त्रिनखाय विद्महे तीक्ष्णदग्धुष्ट्राय धीमहि नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि अग्निः प्रचोदयात् दशरथाय विद्महे सीतावल्लभाय धीमहि रामचन्द्रः प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि हनुमः प्रचोदयात् वेदवेद्याय विद्महे वेङ्कटेशाय धीमहि श्रीनिवासः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि दुर्गे प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा मे पापं दूर्वादुस्वप्ननाशिनी अण्डात् प्ररोहन्ते परुषः परीनो दूर्वे प्रतनु सहस्रेण शतेन च शतेन प्रतनोष सहस्रेण विरोहसि देवीष्टके विधेमहविषामयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा धारयिष्यामि रक्षस्व मां पदे पदे जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः दुर्गानि विश्वानादेव सिन्धुन्दुरिता यज्ञेऽग्निवर्णान् तपसाज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः त्वं पारयानद्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा बहुलान उर्वे भवादोकायतनयाय शय्यो वाणिनो दुर्गः जातवेदः सिन्धुर्ननावादुरिताति परुषीणे सहमानमुग्रमग्निगोः वेम परमात्सधस्थातु परिषदति दुर्गानि विश्वाक्षामद्देवो अतिदुरितात्यग्निः अद्धरेषु सनाच्च होदानज्ञश्च सत्स्रीर्जाग्नेतमगं विप्रयस्वामभ्यन्तरौपतमायजस्वाभिर्जुष्टमनुजो निषिक्तं तमेन्द्रविष्णोरनुसञ्चरेम पृष्ठमभिसंवसानो वैष्णवीं लोक इहमागयन्ता राजाधिराजाय प्रसह्य साहिने वयं वै शरणाय कुर्महे कामान् कामकामाय मह्यौ कामेश्वरो वै श्रवणो ददातु वेराय वै श्रवणाय तत्ब्रह्मा तद्वायुः तदात्मा तत्सर्वं तत्पुरोर्नमः तस्सरति भूतेषु गुहायां विश्वमूर्तिषु यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं ब्रह्मस्त्वं ब्रह्मत्वं प्रजापतिः तदा पापो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्सु परो विष्णवे शरं निर्वपदे नो वै विष्णुः एवान्तरः भजतिष्ठते गोत्रयोते विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठाये स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि नो विष्णुः प्रचोदयात् जातं प्रपद्यामि सत्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमात्फलाय नमः देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः
సన్నిహితం గుహాయాం విభ్రాజతే తద్వితయో నిజంతే వేదాంత విజ్ఞాన సునిశ్చితార్థ సన్యాస యోగాఖ్యపజశుద్ధ సత్వా బ్రహ్మలోకే తు పరాంతకాలే పరామృతాత్ పరిముచ్యంతి సర్వే రక్తం విపాపం పరమేష్ణభూతం యత్పుండరీకో పురమత్యగత్వస్థం ద్రావిడగ్గం గగనం విశోకస్తస్మిన్ యదంతస్తదుపాసితవ్యం వేదాలో స్వరః ప్రోక్తో వేదాంతే చ ప్రతిష్ఠితః తస్య ప్రకృతిరస్య యః పరః స మహేశ్వరः మహాకాళీ మహాలక్ష్మీ మహాసరస్వత్యాత్మక శ్రీ రాజరాజేశ్వరీ స్వరూపిణి బాలా త్రిపుర సుందరీ దేవ్యై నమః మండపస్థిత ఆవాహితేభ్యః సర్వేభ్యో దేవతాభ్యో నమః స్వామివారి దగ్గర వేసి నమస్కారం చేయండి పాదారవిందయోః వేదోక్త సువర్ణ దివ్య మంత్ర పుష్పం సమర్పయామి